ॐ श्री गणेशाय नमः। श्री दुर्गायै नमः। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हारबद्धमालान्नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम्। ॐ ऋषिरुवाच। आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः। ददृशुस्ते ततो देवी मीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने। ते दृष्ट्वा तां समादातु मुद्यमञ्चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः। ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मशीवरणमभूत्तदा। भ्रुकुटीकुटिलात्तस्या ललाटफलकादृतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरीधाना शुष्कमासान्तिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सावेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीडा मभक्षयत तद्बलम्। पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम्। एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यो मुरसान्यमपोथयत्। तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तदबलं सर्वमसुराणां दुरात्मनां ममरदा भक्षयच्चान्या नन्याश्चाताडयत्तथा। असिना निहताः केचित् केचित् खट्वाङ्गताडिताः जगमुर्विनाशमसुरा दन्ताग्राभिहतास्तथा। क्षणेन तदबलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डोभिदुद्राव ताङ्कालीमतिभीषणां शरवरशैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः। तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबहूनि घनोदरं। ततो जहासा तिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला। उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनात्। अथ मुण्डोऽभ्यधावत् तान् दृष्ट्वा चण्डन्निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा। हतशेषन्ततः सैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं। शिरश्चण्डस्य काली च
गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास मिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भन्निशुम्भञ्च हनिष्यसि। ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितञ्चण्डिकावचः यसमाच्चण्डञ्च मुण्डञ्च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि। ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमोत्सवः जगदम्बारपणमस्तु। सत्याः सन्तु यजमानस्य कामाः।